CIET NCERT द्वारा प्रस्तुतमस्ति सप्तमकक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकम्। षष्ठः पाठः। पृष्ठसङ्ख्या 57। पृष्ठस्य दक्षिणभागे एकं QR कोड् अस्ति। अत्र पाठसम्बद्धां सन्दर्भसामग्रीं प्राप्नुमः। क्रीडां वयं श्लोकान्त्याक्षरीम्। अत्र पृष्ठे बहूनि चित्राणि सन्ति। प्रथमे चित्रे बालिका तिस्रः सन्ति। प्रथमा बालिका वदति, सखि दीपिके, वयम् अधुना क्रीडितुम् अभिलषामः। तर्हि तस्याः सखी वदति, अरे भारती, बहिः वृष्टिः अस्ति, कथं क्रीडामः? ये चित्रे बालिकाः परस्परं वार्तालापं कुर्वन्ति। वृष्टिः अस्तु नाम, इच्छा अस्ति चेत् क्रीडामः, बहिर्गमनस्य आवश्यकता एव नास्ति। एषा नूतना क्रीडा अस्ति भो, अन्त्याक्षरी क्रीडा इति। किम् अन्त्याक्षरी क्रीडा? अहमपि क्रीडामि। तृतीये चित्रे बहवः बालिकाः परस्परं वार्तालापं कुर्वन्ति। एका वदति, अवश्यम् आगच्छन्तु, वयं सर्वे क्रीडामः। अपरा वदति, सखी, तर्हि क्रीडायाः नियमान् सूचयतु। अपरत्र चित्रे सा बालिका क्रीडायाः नियमानि वदति। वयं गणद्वयं रचयामः। प्रथमगणस्य नाम ज्ञानमाला, एवञ्च द्वितीयगणस्य नाम रत्नमाला। आदौ प्रथमगणस्य सदस्यः एकं पद्यं गायति। तस्य पद्यस्य अन्तिमेन व्यञ्जनवर्णेन द्वितीयगणस्य सदस्या वा अन्यं श्लोकं गायति। एवं क्रमशः क्रीडा प्रचलति। तर्हि अपरा सखी वदति, अहो, महान् आनन्दः भविष्यति, तर्हि क्रीडामः। आदौ ज्ञानमालागणः र इति अक्षरात् पद्यं गायति, ततः रत्नमालागणः वदति। पृष्ठसङ्ख्या 58। द्वे गणे स्तः ज्ञानमालागणः, रत्नमालागणः। प्रथमं ज्ञानमालागणः र इति वर्णेन श्लोकस्य आरम्भं करोति। रूपयौवनसम्पन्ना विशालकुलसम्भवाः, विद्याहीना न शोभन्ते, निर्गन्धा इव किंशुकाः। तर्हि रत्नमालागणः क इति वर्णेन श्लोकस्य आरम्भं करोति। काव्यशास्त्रविनोदेन कालो गच्छति धीमतां, व्यसनेन च मूर्खाणां, निद्रया कलहेन वा। व इति वर्णेन ज्ञानमालागणः वदति, विद्याविवादाय धनं मदाय, शक्तिः परेषां परपीडनाय, खलस्य साधोर्विपरीतमेतत्, ज्ञानाय दानाय च रक्षणाय य। तर्हि रत्नमालागणः इति य इति वर्णेन श्लोकं गायति। येषां न विद्या न तपो न दानं, ज्ञानं न शीलं न गुणो न धर्मः, ते मर्त्यलोके भुवि भारभूताः, मनुष्यरूपेण मृगाश्चरन्ति। त ज्ञानमालागणः तदावृत्तिश्च कीर्तिश्च, लक्ष्मीर्वाणी यशस्विनी, तत्त्वज्ञानं परा शान्तिर्यदा विद्या भवेत्तव। व रत्नमालागणः वदति, विद्या नाम नरस्य रूपमधिकं, प्रच्छन्नगुप्तं धनं, विद्या भोगकरी यशः सुखकरी, विद्या गुरूणां गुरु,
विद्याबन्धुजनो विदेशगमने विद्यापरा देवता विद्याराजसु पूज्यते न हि धनं विद्याविहीनः पशुः। श तर्हि ज्ञानमालागणः श इति वर्णेन वदति। शनैः पन्थाः शनैः कन्थाः शनैः पर्वतलङ्घनं शनैर्विद्या शनैर्वित्तं पञ्चेतानि शनैः शनैः। न इति वर्णेन रत्नमालागणः वदति। न विद्यया विना सौख्यं नराणां जायते ध्रुवम् अतो धर्मार्थमोक्षेभ्यो विद्याभ्यासं समाचरेत्। त इति वर्णेन ज्ञानमालागणः श्लोकं वदति। ताराणां भूषणं चन्द्रः लतानां भूषणं सुमं पृथिव्याः भूषणं राजा विद्या सर्वस्य भूषणं। न अथवा न इति वर्णेन रत्नमालागणः वदति। न चौरहार्यं न च राजहार्यं न भ्रातृभाज्यं न च भारकारी व्यये कृते वर्धतेव नित्यं विद्या धनं सर्वधनप्रधानम् इति श्लोकान्त्याक्षरी। रूपयौवनसम्पन्ना विशालकुलसम्भवाः विद्याहीना न शोभन्ते निर्गन्धा इव किंशुकाः। पदच्छेदः। रूपयौवनसम्पन्नाः विशालकुलसम्भवाः विद्याहीनाः न शोभन्ते निर्गन्धाः इव किंशुकाः। अन्वयः। रूपयौवनसम्पन्नाः विशालकुलसम्भवाः परन्तु विद्याहीनाः जनाः निर्गन्धाः किंशुकाः इव न शोभन्ते। भावार्थः। येषां सुन्दरं रूपमस्ति यौवनमस्ति उत्तमे कुले जन्म अपि प्राप्तं किन्तु ते यदि विद्यायाः अर्जनं न कुर्वन्ति तर्हि तेषां शोभा न भवति। यथा पुष्पिताः पलाशवृक्षाः दर्शने अतीव सुन्दराः सन्ति किन्तु तेषु सुगन्धः न भवति। जनाः तेषाम् उपयोगं न कुर्वन्ति। अतः रूपस्य यौवनस्य उच्चकुलस्य च अपेक्षया विद्या एव श्रेष्ठा। पृष्ठसङ्ख्या 49। काव्यशास्त्रविनोदेन कालो गच्छति धीमतां व्यसनेन च मूर्खाणां निद्रया कलहेन वा। पदच्छेदः। काव्यशास्त्रविनोदेन कालः गच्छति धीमतां व्यसनेन च मूर्खाणां निद्रया कलहेन वा। अन्वयः। धीमतां कालः काव्यशास्त्रविनोदेन मूर्खाणां च कालः व्यसनेन निद्रया कलहेन वा गच्छति। भावार्थः। बुद्धिमन्तः जनाः काव्यानां शास्त्राणां च अनुशीलनेन समयस्य सदुपयोगं कुर्वन्ति परन्तु मूर्खजनाः शयनं कृत्वा परस्परं कलहं कृत्वा अथवा दुर्व्यसनेन अमूल्यसमयस्य दुरुपयोगं कुर्वन्ति। अतः वयं नित्यं विद्याभ्यासेन पठनेन लेखनेन वा समयस्य सदुपयोगं कुर्मः। अत्रेकं चित्रं प्रदत्तमस्ति। चित्रे प्रातः कालः अस्ति। सूर्यः उदेति पक्षिणः इतस्ततः उड्डीयन्ते। द्वौ जनौ आसन्दे उपविष्टौ स्तः। द्वौ स्वस्वपुस्तके पाठस्य अभ्यासं कुर्वतः। विद्याविवादाय धनं मदाय शक्तिः परेषां परपीडनाय खलस्य साधोर्विपरीतमेतत् ज्ञानाय दानाय च रक्षणाय। अत्र एकं चित्रं प्रदत्तमस्ति। चित्रे वृक्षस्य अधोभागे एकः जनः एका महिला तस्य पुत्रश्च दयनीय अवस्थायां सन्ति।
तेषां वस्त्राणि जीर्णानि सन्ति। सम्मुखमेव द्वौ जनौ तेभ्यः वस्त्रप्रदानं कुर्वतः। एतेभ्यः आर्तजनेभ्यः वस्त्रदानेन तेषां महद् उपकारं भविष्यति। श्लोकस्य पदच्छेदः: विद्याविवादाय धनं मदाय शक्तिः परेषां परिपीडनाय खलस्य साधुः विपरीतम् एतत् ज्ञानाय दानाय च रक्षणाय। अन्वयः: खलस्य विद्याविवादाय धनं मदाय शक्तिः परेषां परिपीडनाय च भवति, परं साधुः एतद् विपरीतं। विद्या ज्ञानाय, धनं दानाय, शक्तिः रक्षणाय च भवति। भावार्थः: दुष्टः जनः विद्यायाः उपयोगं कलहार्थं करोति, धनस्य उपयोगम् अहङ्कारार्थं करोति, सामर्थ्यस्य उपयोगम् अन्येषां पीडनार्थं च करोति, किन्तु सज्जनस्य स्वभावः एतस्य विपरीतः भवति। सः विद्यायाः उपयोगम् अन्येषां ज्ञानवर्धनार्थं करोति, धनस्य उपयोगं दानार्थं करोति, सामर्थ्यस्य उपयोगं दुर्बलानां रक्षणार्थं च करोति। पृष्ठसङ्ख्या 6। अत्रेकं चित्रमस्ति। चित्रे एकः जनः विस्मितः अस्ति। तस्य पृष्ठभागे सूर्यः उदेति। बहवः अजाश्च क्षेत्रे चरन्ति। येषां न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो न धर्मः ते मर्त्यलोके भुवि भारभूता मनुष्यरूपेण मृगाश्चरन्ति। पदच्छेदः: येषां न विद्या न तपः न दानं ज्ञानं न शीलं न गुणः न धर्मः ते मर्त्यलोके भुवि भारभूताः मनुष्यरूपेण मृगाः चरन्ते। अन्वयः: येषां जनानां विद्या न, तपः न, दानं न, ज्ञानं न, शीलं न, गुणः न, धर्मः अपि न अस्ति, ते मर्त्यलोके भुवि भारभूताः मृगाः मनुष्यरूपेण चरन्ति। भावार्थः: ये जनाः विद्यां न अर्जयन्ति, कठिनव्रतं न आचरन्ति, दानं न कुर्वन्ति, ज्ञानं न अर्जयन्ति, उत्तमचरित्रवन्तः न भवन्ति, गुणवन्तः न सन्ति, धर्माचरणं न कुर्वन्ति, ते अस्यां भूमौ भारभूताः सन्तः पशवः इव इतस्ततः भ्रमन्ति। अत्रेकं चित्रं प्रदत्तमस्ति। चित्रे वृक्षस्य अधोभागे एकः पण्डितः आसन्दे उपविष्टः अस्ति। तस्य सम्मुखम् एकः ग्रन्थः अस्ति। सः सम्मुख उपस्थितौ बालकौ उपदिशति। तस्य सम्मुखं द्वौ बालकौ आसन्दे उपविष्टौ स्तः। तदा वृत्तिश्च कीर्तिश्च लक्ष्मीर्वाणी यशस्विनी तत्त्वज्ञानं परा शान्तिर्यदा विद्या भवेत् तव। पदच्छेदः: तदा वृत्तिः च कीर्तिः च लक्ष्मीः वाणी यशस्विनी तत्त्वज्ञानं परा शान्तिः यदा विद्या भवेत् तव। अन्वयः: यदा विद्या भवेत् तदा तव वृत्तिः कीर्तिः लक्ष्मीः यशस्विनी वाणी तत्त्वज्ञानं परा शान्तिः च भवेत्। भावार्थः: यदि त्वं विद्याम् अर्जयसि तर्हि त्वम् उद्योगं, यशः, धनं, कीर्तिप्रदां वाणीं, वास्तविकं ज्ञानम्, उत्तमां शान्तिं च प्राप्नोषि। अतः निरन्तरं विद्यार्जनं करणीयम्। पृष्ठसङ्ख्या 61। अत्रेकं चित्रं प्रदत्तमस्ति। चित्रे राजसभायाम् एकः विद्वान् अस्ति, अपरत्र च सम्मुखं राजा अस्ति। विद्वान् राजानं प्रणमति। राजा च विद्वांसं वस्त्राणि ददाति। विद्या नाम नरस्य रूपमधिकं
प्रच्छन्नगुप्तं धनं विद्या भोगकरी यशः सुखकरी विद्या गुरूणां गुरुः विद्या बन्धुजनो विदेशगमने विद्या परा देवता विद्या राजसु पूज्यते न हि धनं विद्या विहीनः पशुः। पदच्छेदः। विद्यानां नरस्य रूपम् अधिकं प्रच्छन्नगुप्तं धनं विद्या भोगकरी यशः सुखकरी विद्या गुरूणां गुरुः विद्या बन्धुजनः विदेशगमने विद्या परा देवता विद्या राजसु पूज्यते न हि धनं विद्या विहीनः पशुः। अन्वयः। विद्यानां नरस्य अधिकं रूपं प्रच्छन्नगुप्तं धनं च अस्ति। विद्या भोगकरी यशः सुखकरी च अस्ति। विद्या गुरूणां गुरुः अस्ति। विद्या विदेशगमने बन्धुजनः भवति। विद्या परा देवता अस्ति। विद्या राजसु पूज्यते धनं न हि पूज्यते। विद्या विहीनः जनः पशुः भवति। भावार्थः। विद्या मनुष्यस्य श्रेष्ठं सौन्दर्यमस्ति। अदृश्यं गुप्तं च धनम् अस्ति। विद्या आनन्दं जनयति कीर्तिं वर्धयति सुखं च प्रददाति। विद्या गुरूणां गुरुः अस्ति। विदेशयात्रायां विद्या बन्धुः भवति। विद्या प्रधाना देवता अस्ति। राजसभासु विदुषाम् एव सम्मानः भवति न तु धनिकस्य। अतः यः विद्याहीनः भवति सः पशुः समानः भवति। अत्र भावार्थं चित्रमानः एकं चित्रं प्रदत्तमस्ति। अत्र चित्रे पूर्वराष्ट्रपतिः श्रीमन् APJ अब्दुल् कलाम महोदयः अस्ति। तस्य सम्मुखम् एका महिला अस्ति। कलाम महोदयः सम्मानपत्रेण तां महिलां सभाजयति। पृष्ठसङ्ख्या 62। अत्र एकं चित्रं प्रदत्तमस्ति। चित्रे द्वौ जनौ पर्वतारोहणं कुर्वन्तौ स्तः। प्रातःकालस्य वेला अस्ति। सूर्यः आकाशे उदेति। शनैः पन्था शनैः कन्था शनैः पर्वतलङ्घनं शनैर्विद्या शनैर्वित्तं पञ्चैतानि शनैः शनैः। पदच्छेदः। शनैः पन्थाः शनैः कन्था शनैः पर्वतलङ्घनं शनैः विद्या शनैः वित्तं पञ्च एतानि शनैः शनैः। अन्वयः। पन्थाः शनैः कन्थाः शनैः पर्वतलङ्घनं शनैः विद्या शनैः वित्तं शनैः च एतानि पञ्चकार्याणि शनैः शनैः करणीयानि। भावार्थः। मनुष्यः सर्वदा गमनसमये सावधानं चलेत्। वस्त्रस्य सीवनं जागरूकतया कुर्यात्। पर्वतस्य उपरि आरोहणं क्रमेण कुर्यात्। विद्याधनं च निरन्तरं प्रयत्नेन अर्जयेत्। एतानि पञ्चकार्याणि शनैः अर्थात् सोपानक्रमेण एव कुर्यात्। अत्र एकं चित्रं प्रदत्तमस्ति। चित्रे वृक्षस्य अधोभागे एकः साधुः तपस्यायां संलग्नः अस्ति। ध्यानं करोति। न विद्यया विना सौख्यं नराणां जायते ध्रुवम् अतो धर्मार्थमोक्षेभ्यो विद्याभ्यासं समाचरेत्। पदच्छेदः। न विद्यया विना सौख्यं नराणां जायते ध्रुवम् अतः धर्म अर्थमोक्षेभ्यः विद्याभ्यासं समाचरेत्। अन्वयः। विद्यया विना नराणां ध्रुवं सौख्यं न जायते अतः धर्म अर्थमोक्षेभ्यः विद्याभ्यासं समाचरेत्। भावार्थः। मानवानां कृते विद्यार्जनम् अत्यन्तम् अनिवार्यं भवति। यदि नराः विद्यार्जनं न कुर्वन्ति तर्हि स्थिरं सुखं न प्राप्नुवन्ति। अतः धर्मसाधनाय अर्थलाभाय मोक्षं प्राप्तुं च विद्याभ्यासं कुर्यात्। पृष्ठसङ्ख्या 63। अत्र एकं चित्रं प्रदत्तमस्ति। रात्रिकालस्य वेला अस्ति। रात्रौ आकाशे चन्द्रमा उदेति। चन्द्रमसं परितः
तारागणाः सन्ति। ताराणां भूषणं चन्द्रः, लतानां भूषणं सुमं, पृथिव्याः भूषणं राजा, विद्या सर्वस्य भूषणं। पदच्छेदः। ताराणां भूषणं चन्द्रः, लतानां भूषणं सुमं, पृथिव्याः भूषणं राजा, विद्या सर्वस्य भूषणम्। अन्वयः। चन्द्रः ताराणां भूषणम् अस्ति, सुमं लतानां भूषणम् अस्ति, राजा पृथिव्याः भूषणम् अस्ति, परं विद्या सर्वस्य भूषणम् अस्ति। भावार्थः। तारकाः चन्द्रेण सह शोभन्ते, लता कुसुमैः सह शोभन्ते, राजा पृथिव्याः शोभां वर्धयति, विद्यया सर्वेषां मनुष्याणां शोभा वर्धते। अत्रेकं चित्रं प्रदत्तमस्ति। चित्रे आसन्दे त्रीणि पुस्तकानि सन्ति। पुस्तकस्य समक्षं महत् प्रकाशः अस्ति। अत्र लेखिनी अपि वर्तते। न चौरहार्यं न च राजहार्यं, न भ्रातृभाज्यं न च भारकारी, व्यये कृते वर्धतेव नित्यं, विद्याधनं सर्वधनप्रधानम्। पदच्छेदः। न चौरहार्यं न च राजहार्यं, न भ्रातृभाज्यं न च भारकारी, व्यये कृते वर्धते एव नित्यं, विद्याधनं सर्वधनप्रधानम्। अन्वयः। विद्याधनं चौरहार्यं न अस्ति, राजहार्यं न अस्ति, भ्रातृभाज्यं न अस्ति, भारकारी च न अस्ति, व्यये कृते विद्याधनं नित्यं वर्धते एव, अतः विद्याधनं सर्वधनप्रधानम् अस्ति। भावार्थः। चोरः धनं चोरयितुं शक्नोति, राजा धनम् अपहर्तुं शक्नोति, भ्रातृषु धनस्य विभाजनं भवितुम् अर्हति, धनस्य व्ययेन धनं न्यूनं भवति, किन्तु विद्यारूपं धनं चोरः चोरयितुं न शक्नोति, राजा तस्य अपहरणं कर्तुं न शक्नोति, विद्याधनस्य विभाजनं न भवति, विद्या भारयुक्ता न भवति, विद्यायाः वितरेण विद्याधनम् इतोपि वर्धते, अतः सर्वधनेषु विद्याधनम् एव प्रमुखं धनम् अस्ति। पृष्ठसङ्ख्या 64। वयं शब्दार्थान् जानीमः। शब्दः अर्थः हिंदी इंग्लिश मातृभाषया अर्थं लिखन्तु। ननु खलु है न इजंट इट रूपयौवनसम्पन्नाः सौन्दर्येण यौवनेन च युक्ताः सौंदर्य और यौवन से संपन्न हैंडसम एंड यूथफुल विशाल कुल संभवाः महती परिवारे जाताः विशिष्ट परिवार में जन्मे हुए बॉर्न इन अ प्रिविलेज्ड फैमिली निर्गंधाः गंधहीनाः गंधहीन विदाउट फ्रेग्रेंस किंशुकाः पलाशवृक्षाः ढाक अथवा टेसु का पेड़ फ्लेम ऑफ द फॉरेस्ट ट्रीज धीमताम बुद्धिमताम बुद्धिमान लोगों का ऑफ इंटेलिजेंट पीपल व्यसनेन भोग विलासेन भोग विलास के द्वारा बाय द एडिक्शन एंड बैड हैबिट्स मदाय गर्वाय अभिमान के लिए फॉर एरोगेंस परिपीडनाय कष्टदानाय कष्ट देने के लिए फॉर ट्रबलिंग खलह दुष्टः दुर्जन विक्ड शीलम वृत्तम चरित्र कैरेक्टर मर्त्यलोके पृथिव्यां संसार में इन दिस वर्ल्ड भुवि भूमौ धरती पर ऑन द अर्थ भारभूताः भारकराः भार बर्डन कठिन व्रतम दीक्षा अथवा संकल्प पूर्वकम कर्म कठोर नियम का पालन स्ट्रिक्ट ऑब्जर्वेंस वृत्ति उद्योगः आजीविका ऑक्यूपेशन
लक्ष्मी ही संपत्ति वेल्थ, यशस्विनी कीर्ति युक्ता कीर्ति से युक्त, एंडोइड विद फेम, तत्वज्ञानम वास्तविकम ज्ञानम, यथार्थ ज्ञान रियल नॉलेज। पृष्ठ संख्या 65। प्रच्छन्न गुप्तम आवृतम रक्षितम च, ढका हुआ और सुरक्षित, कवर्ड एंड कंसील्ड। भोगकरी भोग्य वस्तुनाम प्रदात्री, सुख सुविधाओं को देने वाली अथवा भोग्य वस्तुओं को देने वाली, that which gives materialistic pleasure। यशः सुखकरी या कीर्तिम सुखम च ददाति, ख्याति तथा सुख देने वाली, that which gives fame and happiness। विदेश गमने अन्य देशेषु भ्रमण समये, विदेश जाने पर, while traveling other places। परा श्रेष्ठा श्रेष्ठ ग्रेट, विद्या विहीनः ज्ञान रहितः विद्या रहित, डिवॉइड ऑफ एजुकेशन। पंथाः मार्गः पंथ, द वे अथवा रूट अथवा रोड। कंथा पुरातन वस्त्र ही निर्मितम आस्तरणम, जीर्ण शीर्ण वस्त्रों से बनी मोटी चादर। रग मेड फ्रॉम रैग्स। वित्तम धनम धन मनी। सौख्यम सुखम आनंद हैप्पीनेस। ध्रुवम स्थिरम निश्चित सर्टेन। समाचरेत करणीयम करना चाहिए, शुड डू। अनिवार्यम अत्यंतम आवश्यकम अत्यंत आवश्यक, मैंडेटरी। ताराणाम नक्षत्राणाम नक्षत्रों का, ऑफ द स्टार्स। भूषणम अलंकारः। आभूषण ऑर्नामेंट। सुमम कुसुमम पुष्प फ्लावर। चोरहार्यम चोरेण हरण योग्यम, चोर के द्वारा हरण योग्य, कैन बी स्टोलन बाय थीव्स। मातृभाषया अर्थं लिखन्तु इत्यत्र रिक्तस्थानानि सन्ति। अत्र स्वस्वमातृभाषया शब्दानाम् अर्थानि लिखन्तु। पृष्ठ संख्या 66। शब्दः अर्थः हिंदी इंग्लिश, मातृभाषया अर्थं लिखन्तु। राजहार्यं शासकेन हरणयोग्यं, राजा के द्वारा हरण करने योग्य, एबल टू बी ग्रैबल्ड बाय किंग्स। वितरणेन सर्वेभ्यः प्रदानेन, बांटने से, बाय डिस्ट्रीब्यूशन। भ्रातृभाज्यम भ्रातृभगिनीषु विभाजन योग्यम, भाई बहनों में बांटने योग्य। फिट टू बी डिस्ट्रीब्यूटेड अमंग सिबलिंग्स। भारकारी भारभूतम भारस्वरूप, हैवी। व्यये कृते यदि व्ययः क्रियते, खर्च करने पर, बाय स्पेंडिंग। विद्याधनम विद्या नामकम धनम, विद्यारूपी धन, वेल्थ इन द फॉर्म ऑफ नॉलेज। सर्वधन प्रधानम सर्वेषु धनेषु मुख्यम, सभी प्रकार के धनों में प्रमुख। मोस्ट इम्पॉर्टेंट अमंगेस्ट ऑल काइंड्स ऑफ वेल्थ। वयम अभ्यासम कुर्मः। प्रश्न संख्या 1। अधः प्रदत्तानां प्रश्नानां एकपदेन उत्तरं लिखन्तु। क विद्याहीनाः कीदृशाः किंशुकाः इव न शोभन्ते। रिक्तस्थानं। ख धीमतां कालः कथं गच्छति। रिक्तस्थानं। ग केषां कालः निद्रया कलहेन वा गच्छति। रिक्तस्थानं। घ खलस्य विद्या किमर्थं। रिक्तस्थानं। ङ सज्जनस्य विद्या किमर्थं। रिक्तस्थानं। च चन्द्रः केषां भूषणम् अस्ति। रिक्तस्थानं। छ सर्वधनप्रधानं किम्। रिक्तस्थानं। पृष्ठ संख्या 67। प्रश्न संख्या 2।
अधः प्रदत्तानां प्रश्नानां पूर्णवाक्येन उत्तरं लिखन्तु। क निर्गन्धाः किंशुकाः इव के न शोभन्ते। ख मूर्खाणां कालः कथं गच्छति। ग दुर्जनः विद्यायाः धनस्य शक्तेः च उपयोगं कथं करोति। घ कीदृशाः मनुष्या भुवि भारभूताः भवन्ति। ङ शनैः शनैः कानि साधनीयानि। इत्येषाम् उत्तराणि लिखन्तु। प्रश्नसङ्ख्या 3 उचितान् वाक्यांशान् परस्परं संयोजयन्तु। तालिका 2 प्रदत्ता अस्ति। क तालिका ख तालिका च। क तालिकायां तदा वृत्तिश्च कीर्तिश्च इत्यत्र इति श्लोकस्य अर्धभागः। ख तालिकायां विद्यमानायां यदा विद्या भवेत् तव इति अर्धभागेन सह मेलनं कृतमस्ति इति उदाहरणं प्रदत्तमस्ति। इत्थं प्रकारेण सर्वाणि अर्धभागानि मेलनीयानि सन्ति। क-भागे अन्ये श्लोकांशाः विद्यन्ते। 1 खलस्य साधोर्विपरीतमेतत्। 2 शनैर्विद्या शनैर्वित्तं। 3 विद्याहीना न शोभन्ते। 4 न चोरहार्यं न च राजहार्यं। 5 विद्या राजसु पूज्यते। 6 अतो धर्मार्थमोक्षेभ्यः। ख-भागे 1 पञ्चैतानि शनैः शनैः। 2 निर्गन्धा इव किंशुकाः। 3 न भ्रातृभाज्यं न च भारकारे। 4 ज्ञानाय दानाय च रक्षणाय। 5 विद्याभ्यासं समाचरेत्। 6 न हि धनम्। उचितस्य उचितेन सह मेलनं कुर्यात्। प्रश्नसङ्ख्या 4 उदाहरणानुसारम् अधः रेखाङ्कितानि पदानि आश्रित्य प्रश्ननिर्माणं कुर्वन्तु। क राजा पृथिव्याः भूषणं भवति। अत्र एकम् उदाहरणं प्रदत्तमस्ति। पृथिव्याः इति रेखाङ्कितं पदमस्ति। अस्य उत्तरमस्ति राजा कस्याः भूषणं भवति। इत्थं प्रकारेण अन्यानि रेखाङ्कितपदानि आधृत्य प्रश्ननिर्माणम् अग्रे रिक्तस्थाने कुर्वन्तु। ख साधोः इति रेखाङ्कितं पदं विद्याज्ञानाय भवति। अग्रे रिक्तस्थानं विद्याज्ञानाय भवति। प्रश्नचिह्नं। ग विद्या गुरुणाम् इति रेखाङ्कितं पदं गुरुः। अग्रे विद्या रिक्तस्थानं गुरुः। घ ते मर्त्यलोके भुवि भारभूताः भवन्ति। भारभूताः इति रेखाङ्कितं पदम्। अग्रे ते मर्त्यलोके भुवि रिक्तस्थानं भवन्ति। अत्र रिक्तस्थानेषु प्रश्ननिर्माणं कुर्वन्तु। पृष्ठसङ्ख्या 68 ङ विद्याहीनाः न शोभन्ते। अत्र विद्याहीनाः इति रेखाङ्कितं पदम्। अग्रे रिक्तस्थानं न शोभन्ते। च सर्वस्य लोचनं शास्त्रं। शास्त्रमिति रेखाङ्कितं पदं वर्तते। अग्रे सर्वस्य लोचनं रिक्तस्थानं। छ विद्या राजसु पूज्यते। अत्र विद्या इति रेखाङ्कितं पदम्। अग्रे रिक्तस्थानं राजसु पूज्यते। ज काव्यशास्त्रविनोदेन कालो गच्छति धीमताम्। काव्यशास्त्रविनोदेन इति रेखाङ्कितं पदमस्ति। अग्रे रिक्तस्थानं धीमतां कालो गच्छति। रिक्तस्थानेषु प्रश्ननिर्माणम्। अत्र रिक्तस्थानेषु रेखाङ्कितानि पदानि आधृत्य प्रश्ननिर्माणं कृत्वा लिखन्तु। प्रश्नसङ्ख्या 5 मञ्जूषातः समुचितानि पदानि स्वीकृत्य रिक्तस्थानानि पूरयन्तु। मञ्जूषा प्रदत्ता अस्ति। अत्र पदानि सन्ति रक्षणाय, मदाय, विवादाय, परिपीडनाय, ज्ञानाय, दानाय। अत्र लिखितमस्ति सज्जनस्य शक्तिः रिक्तस्थानं, विद्या रिक्तस्थानं, धनं रिक्तस्थानम्। अपि च अपरत्र
दुर्जनस्य अधोभागे लिखितमस्ति शक्तिः रिक्तस्थानं, विद्या रिक्तस्थानं, धनं रिक्तस्थानम्। उभयत्र मञ्जूषातः पदानि चित्वा उचितरिक्तस्थानेषु लिखन्तु। प्रश्नसङ्ख्या 6। उदाहरणानुसारम् अधोलिखितानां पदानां विभक्तिं वचनं च लिखन्तु। एकम् उदाहरणं प्रदत्तमस्ति, यथा ताराणां रिक्तस्थाने लिखितमस्ति षष्ठी विभक्तिः, अपरत्र लिखितमस्ति बहुवचनं। ताराणाम् इत्यत्र षष्ठी विभक्तिः अस्ति, बहुवचनम् अस्ति। एवं प्रकारेण अधोभागे पदानि सन्ति, अत्र आत्मना रिक्तस्थानेषु तेषां विभक्तिः वचनं च लिखन्तु। क विद्यां रिक्तस्थानं रिक्तस्थानं, ख धनस्य रिक्तस्थानं रिक्तस्थानं, ग कलहेन रिक्तस्थानं रिक्तस्थानं, घ नराणां रिक्तस्थानं रिक्तस्थानं, ङ मर्त्यलोके रिक्तस्थानं रिक्तस्थानं, च ज्ञानाय रिक्तस्थानं रिक्तस्थानं, छ राजसु रिक्तस्थानं रिक्तस्थानं। पृष्ठसङ्ख्या 69। योग्यता विस्तरः। अत्र द्वे चित्रे स्तः। एकस्मिन् चित्रे एका बालिका आसन्दिकायां पुस्तकं धृत्वा पठनं करोति। अपरत्र चित्रे एकः बालकः आसन्दे उपविष्टः अस्ति, तस्य समीपे लघुदीपः अस्ति, तस्य प्रकाशे सः पुस्तकं पठति। विद्यायाः सन्दर्भे श्लोकाः। नास्ति विद्या समो बन्धु, नास्ति विद्या समः सुहृत्, नास्ति विद्या समं वित्तं, नास्ति विद्या समं सुखम्। विद्याभ्यासस्तपो ज्ञानम् इन्द्रियाणां च संयमः, अहिंसा गुरुसेवा च निःश्रेयस्करं परम्। ज्ञातिभिर्वर्णयन्ते नैव चोरेणापि न नीयते, दानेनैव क्षयं याति विद्यारत्नं महाधनम्। विद्या इति शब्दस्य रूपाणि। एकवचनं, द्विवचनं, बहुवचनं। प्रथमा विभक्तिः विद्या विद्ये विद्याः। द्वितीया विभक्तिः विद्यां विद्ये विद्याः। तृतीया विभक्तिः विद्यया विद्याभ्यां विद्याभिः। चतुर्थी विभक्तिः विद्यायै विद्याभ्यां विद्याभ्यः। पंचमी विभक्तिः विद्याया विद्याभ्यां विद्याभ्यः। षष्ठी विभक्तिः विद्यायाः विद्ययोः विद्यानां। सप्तमी विभक्तिः विद्यायां विद्ययो विद्यासु। संबोधनम् हे विद्ये हे विद्ये हे विद्याः। परियोजनाकार्यम् एकं क त व म य इति पञ्चभिः वर्णैः श्लोकान् सङ्गृह्य स्फोरकपत्रे लिखन्तु। शिक्षकस्य अनुमत्या कक्षाभित्तिषु स्थापयन्तु। 2. यथा अस्मिन् पाठे अन्त्याक्षरीश्लोकाः दत्ताः सन्ति, तथैव विविधस्रोत्रेभ्यः ग्रन्थालयः, अन्तर्जालम्, अध्यापकाः, मित्राणि इत्यादिभ्यः सुभाषितानि चित्वा अन्त्याक्षरीक्रमेण लिखन्तु। पृष्ठसङ्ख्या 70। कार्यकलापः एकं पदान्त्याक्षरी क्रीडा। कक्षायां पदान्त्याक्षरीं क्रीडन्तु। यथा प्रथमः छात्रः रामः, मकारः अन्तिमः वर्णः। द्वितीयः छात्रः मानवः, वकारः अन्तिमः वर्णः। तृतीयः छात्रः वनम्, अत्र नकारः अन्तिमः वर्णः। चतुर्थः छात्रः नकुलः। एवमेव अग्रे क्रीडा भविष्यति। वस्तुतः वनम् इति पदस्य अन्ते म वर्तते। यदा पदस्य अन्ते म वर्णः, विसर्गः, अनुस्वारः वा भवति, तदा म वर्णात्, विसर्गात्, अनुस्वारात् च पूर्वस्थं व्यञ्जनवर्णं स्वीकृत्य एव अग्रिमं पदं वक्तव्यम्। 2. क्रियापदानां स्मरणक्रीडा।
छात्राः क्रियापदानां स्मरणक्रीडां कर्तुं शक्नुवन्ति। यथा प्रथमः छात्रः गच्छति, द्वितीयः छात्रः गच्छति पठति, तृतीयः छात्रः गच्छति पठति लिखति, चतुर्थः छात्रः गच्छति पठति लिखति नयति। प्रथमः छात्रः यत् क्रियापदं वदति, द्वितीयः छात्रः तत् क्रियापदम् उक्त्वा द्वितीयं नूतनं क्रियापदं वदति। तथैव तृतीयः छात्रः प्रथमं द्वितीयं च क्रियापदम् उक्त्वा नूतनं क्रियापदं वदति। एवमेव क्रियापदानां स्मरणक्रीडा अनुवर्तते। 3 वर्णलेखन्या अधोलिखितं श्लोकं पूरयन्तु। क्षणशः कणशश्चैव विद्यामर्थं च साधयेत्, क्षणे नष्टे कुतो विद्या, कणे नष्टे कुतो धनम् इति स्पष्टं लिखितं नास्ति। अत्र बिन्दुना अत्र लिखितमस्ति, स्वलेखन्या प्रगाढं लिखन्तु इति 6 पाठः समाप्तः। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं, ध्वन्याङ्कनं वीरेन्द्र रावत, वाचनस्वरः डॉक्टर चंचल झा, निर्माणसहयोगिनः कुसुमलता, निर्देशनं निर्माणं च विमलेश चौधरी, प्रस्तुतिः च CIET NCERT नवदेहली भारतम्। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं, ध्वन्याङ्कनं वीरेन्द्र रावत, वाचनस्वरः डॉक्टर चंचल झा, निर्माणसहयोगिनः कुसुमलता, निर्देशनं निर्माणं च विमलेश चौधरी, प्रस्तुतिः च CIET NCERT नवदेहली भारतम्।